श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं शङ्करं लोकशङ्करं वेदान्ताचार्यमाचार्यं भास्करं ज्ञानभास्करं धर्मसंस्थापिनं वन्दे धर्मसंस्थापिनं वन्दे काळहस्तं जगद्गुरुं श्री काळहस्तं।